मम संस्कृतस्य प्रवेशद्वारः अयम् एव महान् पुरुषः वर्तते। अतः एतेषां मम जीवने नाम अनन्ताः उपकाराः सन्ति। अतः एतान् महोदयान् अहं कदापि न विस्मरामि। तर्हि भवताम् अत्र स्वागतमस्ति आदरणीयः शिखरचन्द महोदयः। सर्वप्रथमं जैनदर्शने तत्र शास्त्रीणं कृत्वा अनन्तरं ते आचार्यं संस्कृतसाहित्यविषये आचार्यं कृतवन्तः। अनन्तरं वर्षत्रयं यावत् दिगम्बर संस्कृत आचार्य संस्कृत महाविद्यालये भवन्तः अध्यापनं कृतवन्तः। अनन्तरं केन्द्रीय विद्यालये भवन्तः पुनः अध्यापनं कृतवन्तः। अधुना देहली मध्ये सर्वकार विद्यालये नाम केन्द्रीय तत्र गवर्नमेंट सर्वकार पक्षतः विद्यालयः वर्तते। तस्मिन् विद्यालये भवन्तः अधुना उच्च प्राध्यापक रूपेण वर्तन्ते। अतः भवताम् अत्र वयं सर्वे अपि स्वागतं कुर्मः। अपरः अत्र वर्तते नयन जैनः। मम अनुजः वर्तते, तथापि अनेन अहं नाम नैकानि नूतनानि वस्तूनि अहं जानामि। अतः भवतु मम अनुजः, तथापि ज्ञानी पुरुषः अस्ति। अधुना नयनः 5 वर्षीय जयपुर प्रान्ते यः पाठ्यक्रमः प्रचलति तं पाठ्यक्रमं पठित्वा अधुना शिक्षाशास्त्रीं करोति। तथा च जयपुरे ये संस्कृत छात्राः आगच्छन्ति, नूतनाः छात्राः आगच्छन्ति, तान् छात्रान् अयं पाठयति। तथा च नैकवारं स्टेट लेवल कॉम्पिटिशन्स राज्यस्तरीय प्रतियोगितासु श्लोक रचनायां तथा भाषणे अयं स्थानं प्राप्तवान्। रजत पदकं नाम सिल्वर मेडल अयं प्राप्तवान् एकवारं वारद्वयम् इति मन्ये। तर्हि अधुना अपि पुनः राष्ट्रीय संस्कृत संस्थाने भवान् भाषण स्पर्धासु वाद विवाद प्रतियोगितासु तथा अनुवाद प्रतियोगितासु भवान् स्थानं प्राप्नोति। और इस बार कॉलेज की तरफ से नाम तत्र संस्थान पक्षतः भवान् अधुना पुरी नगरम् अपि गतवान्। तर्हि तत्र अपि गत्वा भवान् अनुवाद कार्ये आङ्ग्लतः संस्कृते, संस्कृततः आङ्ग्लभाषायाम् अथवा हिन्दीतः संस्कृते, तर्हि अत्र सर्वत्रापि तथा श्लोकरचनायां भवतां रुचिः अस्ति। तर्हि द्वयोः अपि अतिथ्योः अहं स्वागतं व्याहरामि। वयं सर्वे अपि स्वस्वस्थाने करतलध्वनिना एतेषां स्वागतं व्याहरामः। आप लोगों को अस्तु, अहम् एतदेव वक्तुम् इच्छामि। अत्र यावन्तः अपि छात्राः सन्ति अधुना सर्वे अपि संस्कृतप्रवेशिनः एव सन्ति। स्वपरिचयं दातुं शक्नुवन्ति, परिवारपरिचयं दातुं शक्नुवन्ति, प्रथमा विभक्तेः द्वितीया विभक्तेश्च प्रयोगं जानन्ति, लट् लकारस्य एव प्रयोगं जानन्ति, तथा कानिचिद् अव्ययानि एते जानन्ति। तर्हि अधिकतया संस्कृतं न वदन्ति, तथा समयः किम् अस्ति, दिनचर्या किम् अस्ति, प्रातः काले इत्यादिकं किं कुर्वन्ति। नैके छात्राः अत्र कोटा विद्यालयतः अपि सन्ति। तर्हि ते अपि केचन छात्राः अधुना एव प्रथमवारं कनिष्ठ उपाध्याय मध्ये प्रवेशं लब्धवन्तः। तर्हि तादृशाः छात्राः अपि सन्ति। तो अनेके जनाः वयोवृद्धाः सन्ति, तथापि संस्कृतं पठितुं रुचिवन्तः वर्तन्ते, अतः संस्कृतं पठन्ति। अहं न जानामि अधुना ते ज्ञातुं शक्नुवन्ति न वा, परन्तु अल्पम् अल्पं ज्ञानं भवति इति मम मनसि विश्वासः अस्ति। तर्हि तथापि सर्वेषां छात्राणामपि अद्य अन्तिमम् एव सत्रम् अस्ति। अतः यावदपि पठितम् अद्य भवतां समीधे अतिथिद्वयम् अस्ति। तर्हि यदपि पठितं, यदपि भवन्तः प्रष्टुम् इच्छन्ति, पूछना चाहते हो, यदपि वक्तुम् इच्छन्ति, जो कहना चाहते हो, अद्य वार्तां कुर्वन्तु। सर्वप्रथमम् अहम् आदरणीय शिखरचन्द महोदयान् अहं निवेदयामि, संस्कृत भाषायाः उपरि अथवा संस्कृत भाषा का क्या महत्व है, जीवन में कैसे हेल्प कर सकता है। बड़ी उम्र में भी काम आता है, छोटी उम्र में तो करियर के हिसाब से तो काम आ ही जाता है, परंतु जीवन सुधारने के लिए भी काम में आती है ये भाषा। अतः तान् अहं निवेदयामि, अस्मान् उपकुर्वन्तु। धन्यवादाः मान्य
मंथनकाला इति मम प्रियः शिष्यः। वस्तुतः एषः यथा उक्तवान् तथा महान् अहं नास्मि, अथवा तावन्तः गुणाः मम सकाशे न सन्ति, तथापि यत्किञ्चित् अहं जानामि तत् अत्र प्रस्तोतुम् इच्छामि। सर्वप्रथमं देवं स्मरामि। नमो अरिहन्ताणं, नमो सिद्धाणं, नमो आयर्याणं, नमो वज्रायाणं, नमो लोये सव्वसाहूणम्। पंचपरमेष्टि भगवतां जय। अत्र भवन्तः सर्वेपि संस्कृतं भाषन्ते इति हेतोः अहं भवतां सर्वेषां स्वागतमपि करोमि, पुनः वर्धापनानि अपि वदामि। यतोहि संस्कृतं वदन्ति इति शुद्धं वदन्ति, शुद्धां भाषां वदन्ति इति प्रथमं गौरवं भवद्भिः मनसि स्थापनीयम्। संस्कृत शब्दस्य अर्थः एव भवद्भिः ज्ञातः स्यात्। अनेन वर्येण तत् भवद्भ्यः बोधितं स्यात् यत् संस्कृतं नाम परिष्कृतं शुद्धा भाषा, अर्थात् एषा भाषा आरम्भकालतः इदानीं यावत् यां यत्तां भवति तत्र अस्यां भाषायां परिष्कारः अभवन्, पुनः एषा संस्कृतम् इति इदानीं ज्ञायते। संस्कृतं नाम शुद्धं वर्तते। अतः भवन्तः शुद्धां भाषां वदन्ति, अन्यासु भाषासु तावती शुद्धिः नास्ति। तत्र व्याकरणिकाः दोषाः अथवा भाषागतदोषाः सन्ति। वैज्ञानिकाः अपि वदन्ति यत् विश्वस्मिन् विश्वे सर्वं शुद्धं यदि कदाचित् भाषां वक्तुं शक्नुमः चेत् संस्कृतम् एव तादृशी भाषा अस्ति। तस्याः वाक्यसंरचना अपि तादृशी अस्ति। यथा वयं जानीमः एव, आंग्ले यदि कश्चन वदति सः विद्यालयं गच्छति, ही गोस् टू स्कूल, परन्तु तस्य स्थानपरिवर्तनेन कश्चन बालकः वदति स्कूल गोस् टू शी और ही वट एवर, तर्हि तस्य अर्थः एव परिवर्तितः जायते। परन्तु संस्कृते तथा न भवति। सः विद्यालयं गच्छति, विद्यालयं सः गच्छति, गच्छति सः विद्यालयं, कथाम् अपि वयं वक्तुं शक्नुमः। तत्र तस्य कारणमस्ति यत् अत्र विभक्ति प्रत्येकस्मिन् शब्दे विभक्ति प्रयोगः क्रियते, तेन तत्र अर्थस्य हानिः न जायते। स्थानपरिवर्तनेन अर्थस्य हानिः न जायते। पुनः एकम् आदर्शम् अत्र वक्तुम् इच्छामि। वर्षचतुष्कः अभवत् अथवा 5 वर्षेभ्यः पूर्वं CBSE इत्यस्य परीक्षा या जाता, तस्य सम्पूर्णे भारते प्रथमं स्थानं यः छात्रः लब्धवान्, सः स्वकीयम् अनुभवं पत्रिकासु पुनः समाचारपत्रेषु अपि उक्तवान्। सः उक्तवान् यत् मम बुद्धेः यत् कारणम् अस्ति तत् अस्ति संस्कृतं। वर्षद्वयात् पूर्वं मम सम्पर्कः एकस्मिन् मम पितुः एकेन मित्रेण जातः। सः मां संस्कृतपठनाय, संस्कृतसम्भाषणाय च प्रेरितवान्। अहं सम्भाषणं ज्ञातवान्। तस्मात् कालात् एव अहम् अनुभूतवान् यत् मम बुद्धेः स्तरम् इदानीं वर्धते। सः तस्य अनुभवमपि स्थापितवान्, पुनः उक्तवान्, सङ्कल्पं कृतवान् यत् अहम् आजीवनम् इदानीम् अन्यान् अपि छात्रान् संस्कृतसम्भाषणाय प्रेरयिष्यामि। कथं तेषां बुद्धेः स्तरं वर्धताम् इति तस्य अनुभवः अस्ति। भवन्तः सर्वेपि संस्कृतं शिक्षन्ते पुनः भाषन्ते चेत् भवतां नितरां बुद्धिः वर्धिष्यते इति मे विश्वासः अस्ति। भवन्तः अपि विश्वासेन वयम् एतत् कार्यं कर्तुं शक्नुवन्ति इति भवन्तां किं वर्धापनानि ददामि यत् भवन्तः संस्कृतं भाषन्ताम्। पुनः संस्कृतस्य महत्त्वं शास्त्रीयदृष्ट्या अपि वर्तते, पुनः भाषिकदृष्ट्या वर्तते एव। वैज्ञानिकी भाषा अस्ति। अस्यां भाषायां किं भवति, शुद्धोच्चारणस्य उपरि ध्यानं दीयते। अन्यासु भाषासु वर्णानाम् उच्चारणं यद्वा तद्वा अपि कर्तुं शक्यते, अन्यथा प्रादेशिकस्तरस्य प्रादेशिकभाषायाः तत्र प्रादेशिकप्रभावः तत्र आगच्छति। अतः कदाचित् वर्णानाम् उच्चारणे दोषाः जायन्ते। यथा अहं स्वकीयम् अनुभवं वदामि। अहं दक्षिणप्रदेशे कार्यं कृतवान्, तत्र आन्ध्रप्रदेशे। ते किं वदन्ति, वर्गस्य तृतीयं वर्णं यद् भवति
तथा यथा ग वर्तते, ज वर्तते, द वर्तते, एतेषां वर्णानां स्थाने ते चतुर्थवर्णम् उच्चारयन्ति, पुनः चतुर्थवर्णानां स्थाने तृतीयवर्णम् उच्चारयन्ति। एकम् उदाहरणं वदामि। तत्र मम मित्रं नाम शिष्यः आसीत्। तस्य नाम जयन्तः अस्ति। स जयन्तस्य आङ्ग्ले यत् लिखति JAYANTH एवं लिखति। अब जयन्तः इत्यत्र TH किमर्थम् आगच्छति? सः जयन्तः एवं लिखति, परन्तु उच्चारयति जयन्तः। लेखने जयन्तः इति लिखति, उच्चारणं जयन्तः इति करोति। एवं यदि मधुरं यदि वयं वदामः ते मधुरम् इति वदिष्यन्ति। एवं तेषां प्रादेशिकप्रभावः भाषायाः दोषः वर्तते, परन्तु संस्कृते आरम्भकालात् एव वर्णानाम् उच्चारणस्थानानि अपि प्रदत्तानि सन्ति। कः वर्णः कस्मात् उच्चारणस्थानात् वक्तव्यम् इति तत् वर्णशुद्धिः एव आरम्भे जायते चेत् अस्माकम् उच्चारणम् आरम्भतः जीवनपर्यन्तं शुद्धं भवति। इदानीं भवतः एकां स्वकीयम् इतोपि अनुभवं वक्तुम् इच्छामि। अहं यत्र कुत्रापि गच्छामि, प्रवचनात्यादिकं करोमि अथवा देवालये पाठयामि, उच्चारणं करोमि, गायामि, देवपूजां गायामि चेत् सर्वेपि मां वदन्ति, अहो भवताम् उच्चारणम् अत्यन्तं परिष्कृतं वर्तते, शुद्धं वर्तते इति। अहमपि विस्मयं करोमि कदाचित्। अहं किमपि विशिष्टं न करोमि, केवलम् उच्चारयामि, परन्तु सर्वेपि वदन्ति भवतः उच्चारणम् अत्यन्तं सुन्दरम् इति। तस्य कारणं केवलम् एकम् अस्ति, अहं संस्कृतसम्भाषणं ज्ञातवान्, शिक्षितवान्। अन्यथा अहमपि यस्मात् प्रदेशात् अस्मि तत्रापि भाषायाः दोषाः भवन्ति, भाषणे दोषाः भवन्ति। अतः यत् एषः यः यशः इदानीम् अहं वक्तुम् इच्छामि। ग्रीष्मकाले एकं शिबिरं पाठितवान् अहं। शिबिरपाठनेन तत्र उच्चारणं यत् कृतवान्, जनाः वदन्ति कृपया एतस्य उच्चारणस्य रिकार्डिङ्ग् कृत्वा प्रेषयन्तु। अहं तत्र 5 स्तोत्राणि पाठितवान्। सः अनेके जनाः आगत्य अथवा दूरवाणीं कृत्वा उक्तवन्तः यत् कृपया तेषां रिकार्डिङ्ग् कृत्वा प्रेषयन्तु। एकस्य तु दूरवाणी आगच्छति चेत् सा भगिनी किं वदति यत् हे भ्रातः, कृपया सर्वाणि अपि स्तोत्राणि रिकार्डिङ्ग् कृत्वा प्रेषयतु, यतोहि वयं प्रतिदिनम् अस्माकं कक्षे तत् रिकार्डिङ्ग् चालयामः। यथा भक्तामस्तोत्रस्य रिकार्डिङ्ग् अनुराधा पौडवाल इत्यादिकं कृतवत्यः, ताः रिकार्डिङ्ग् तत्र चलन्ति। तथैव ते उक्तवन्तः भवन्तः अत्यन्तं स्फुटम् उच्चारणं कुर्वन्ति, अतः वयं तथा चालयामः इति कृत्वा सर्वाणि अपि स्तोत्राणि रिकार्डिङ्ग् कृत्वा कृपया प्रेषयतु। एतत् सर्वम् अपि प्रभावम् अस्य संस्कृतसम्भाषणस्य एव वर्तते, अन्य किमपि निमित्तं तत्र नास्ति। अतः भवन्तः सर्वेपि संस्कृतं भाषन्ताम्, अन्यानपि शिक्षणाय भाषणाय च प्रेरितान् कुर्वन्तु इति मम प्रार्थना वर्तते। पुनः एषः प्रियशिष्यः भवतः सर्वान् अपि पाठयति, मन्थनगाला इति। एतस्यापि विशेषता वर्तते, यत्र कुत्रापि छात्रेषु आदर्शस्य यदि वयम् उदाहरणं दद्मः चेत् मन्थनगाला इति एकः एव नाम आगच्छति। अस्य विशेषता आसीत्, यावत् अस्य संशयः दूरं न भवति तावत् शिक्षकः अग्रे वर्धितुं न शक्यते इति न शक्नोति। एतत् विशेषता शिष्यस्य एषा एव विशेषता। वस्तुतः शिक्षणे उत्तमा भवति, पाठने अपि आनन्दः आगच्छति, वयमपि जानीमः नूतनान् तत्र प्रत्ययान् इति। एवम् अस्य स्वागतं करोमि। पुनः धन्यवादान् ज्ञापयामि, एषः मह्यम् अवसरं दत्तवान्। अन्यदपि भवतां काचित् जिज्ञासा वर्तते चेत् वक्तुं शक्यते। नमामि कोटिशान धन्यवादान ज्ञापयामि। और जब मैं पढ़ा करता था, तो हम लोगों का 12th का कोर्स चलता था और 12th का कोर्स बहुत बड़ा माना जाता था तभी संस्कृत का। पर अब मैं गुरुजी को बार बार प्रश्न अहं करोमि स्म, वारं वारं यावत् पर्यन्तं न जानामि विषयं तावत् पर्यन्तं प्रश्नं करोमि स्म। तर्हि अन्ये छात्राः वदन्ति नाम अरे यार पढ़ ले, अभी कोर्स तो पूरा होने दे। परन्तु एते सदैव मम साहाय्यं कृतवन्तः, मम संशयानां निराकरणं कृतवन्तः। तस्मादेव अद्यापि अहं सम्यक् प्रकारेण संस्कृतं वच्मि, वदामि, पठामि, पाठयामि अद्य। तर्हि प्रारम्भे नाम भवताम् एव सर्वेपि उपकाराः सन्ति। अनन्तरम् अस्माकं मध्ये वर्तते नयन जैनः। इसके बाद आप लोगों को 2 अलग अलग रूम्स में भेजा जाएगा।
और आप जो भी सामान्य से सामान्य बातें जानते हैं कि आपका नाम क्या है, आपके घर में माता पिता क्या करते हैं, मातुल आदि क्या करते हैं, भ्राता आदि क्या करते हैं, अनुज अग्रज आदि क्या करते हैं, सुबह शाम को अथवा क्या क्या पसंद है, ये सब सामान्य बातें प्रथमा द्वितीय विभक्ति के बीच में ही आपको जो भी सीखी है वो सामान्य बातें ही करनी है। आपको बस जितना सीखा है उतना ही बोलने की कोशिश करनी है। ठीक है। अधुना अहम नयन महोदयं निवेदयामि कृपया संस्कृत विषये अथवा छात्राणां प्रोत्साहनार्थं किमपि वदन्तु इति। सर्वेभ्यो नमो नमः। प्रथमं तु मंथन महोदयाय अहं धन्यवादं ज्ञापयामि। ते माम् अत्र अवकाशं दत्तवान्, तथा च अत्र ये आतिथ्येन वर्तते शिखर महोदय, तेपि मम गुरवः वर्तते। पुनश्च मंथन महोदयः अपि मम गुरुसदृशः एव। मां यदा कदापि कस्मिन्नपि विषये जिज्ञासा भवति, शङ्का भवति, सर्वप्रथमम् अहं मंथन महोदयम् एव पृच्छामि। मंथन महोदयः यत् पक्षतः ज्ञातवान्, ते किं ज्ञातवान् अहं न जानामि। अहम् एव भवतः माम् एव पाठयति सर्वदा। यदा कदापि अहं श्लोकरचनां करोमि, तस्य प्रक्षालनाय, तस्य शुद्धीकरणार्थम् अहं सर्वप्रथमं मंथन महोदयाय एव प्रेषयामि। एतादृशः मंथन महोदय भवन्तः पाठितवन्तः, ते अपि धन्यवादार्हः, भवन्तः अपि धन्याः भवन्तं पाठितवन्तः। संस्कृतविषये शिखर महोदय बहु किमपि उक्तवान्। संस्कृतस्य वैशिष्ट्यं किम्? अहं तु पुनः वैज्ञानिकाः अपि वदन्ति यत् संस्कृतं परिशुद्धा भाषा, वैज्ञानिकी भाषा। तत्सर्वमपि अहं न वदामि। अहं तु यत् अनुभवामि तदेव वदामि, अधिकं न वच्मि। यदा कदापि अहं मनसि विकलताम् अनुभवामि, कापि चिन्ता मम मनसि वर्तते, तदा अहं किं करोमि? अहं संस्कृतस्य किमपि स्तोत्रं, किमपि पद्यं गृहीत्वा तस्य वारं वारं उच्चारणपूर्वकं, लयपूर्वकं तस्य उच्चारणं करोमि, गायामि, तस्य गायनम् अहं करोमि। तेन किं वर्तते, तेन किं भवति? मम मनसि या चिन्ता वर्तते, यत् किमपि विकलता भवति, तत् पलायते, तत् दूरी भवति। मम मनः प्रसन्नः जायते तेन। अतः संस्कृतेन को लाभः इत्युक्ते अहं तु एवमेव वदामि यत् संस्कृतेन आत्मशुद्धिः भवति, आत्मप्रसन्नता भवति। पुनश्च ये लाभाः शिखर महोदय उक्तवान्, ते तु सन्ति एव। भवन्तः संस्कृतस्य प्रथमं सोपानं अत्र अधीतवन्तः स्युः, यत् कथं परिचयः दातव्यः, कथं गृहीतव्यः च स्वस्य परस्य च। पुनश्च इतोपि भवन्तः संस्कृतं जानीयुः इति मे भावना वर्तते, शुभकामना वर्तते। मंथन महोदय अपि अहं निवेदयामि यत् ते एतादृशः ये उपक्रमः वर्तन्ते ऑनलाइन माध्यमेन पाठनस्य, एवं उपक्रमः भविष्ये अपि तैः आयोज्यमानः स्यात् इति मे भावना वर्तते। इत्युक्त्वा एव विरमामि अहं। सर्वेभ्यः नमो नमः, धन्यवादः। धन्यवादाः आदरणीय नयन महोदयाय अपि बहुशः धन्यवादाः मया उपक्राम्यन्ते। अधुना एकवारम् अहं छात्रान् निवेदयामि, यदि कश्चिदपि सामान्यं प्रश्नं प्रष्टुम् इच्छति चेत्, अभी किसी को भी यहाँ से भी प्रश्न स्टार्ट करना हो तो यहाँ से करते हैं, और फिर एक दो प्रश्न के बाद हम लोग रूम्स में डिवाइड कर लेंगे। एक रूम में आदरणीय शिखर जी होंगे, दूसरे रूम में नयन जी होंगे। तो आप वहां पर बात कर सकते हैं कि आपने कैसे चालू किया, कैसे आपको रुचि प्रारंभ हुई, और जो भी आपको पूछना हो, जो भी आपने क्वेश्चंस बना के रखे, सामान्य सुबह क्या करते हो, क्या क्या स्वाध्याय करते हो, कुछ भी पूछ सकते हैं। और फिर 5 मिनट या 7 मिनट बाद फिर मैं रूम चेंज कर दूंगा। तो जिस रूम में शिखर जी थे वो उस रूम में नयन जी आ जाएंगे, और जिस रूम में नयन जी थे उसमें शिखर जी आ जाएंगे। ठीक है। तो अधुना अहम निवेदयामि, कोई यहाँ से अगर प्रश्न प्रारंभ करना चाहता है तो छात्रेषु हैंड रेज कर लो। सामान्य नाम अपना परिचय देना है सर्वप्रथमं, तथा भवान कुत्र निवसति इति, कुत्र पठति अथवा कुत्र निवासं करोति,
इतना बोल करके किमपि प्रश्नं पृच्छन्तु, लज्जां मा अनुभवन्तु। प्रणत, आदरणीय शिखर महोदय, भवान् कुत्र निवसति? अहं देहल्यां निवसामि। देहली नगरे निवसामि इति एते जानन्ति। रूपाणि यतोहि अकारान्तशब्दानाम् एव जानन्ति अतः। एवम् अस्तु, देहली नगरे अहं निवसामि। तत्र सरिताविहारः इति वर्तते उपनगरं, तत्र निवसामि। भवान् कुत्र निवसति प्रणतः, एतदपि वदतु। ध्वनिः न आगच्छति। प्रणत, आपकी आवाज नहीं आ रही है, फिर से बोलना एक बार। छात्र अध्ययनं करोति। सः प्रश्नं पृच्छति कदाचित् शास्त्ररचनाविषये। स्पष्टं न आगच्छति ध्वनिः। हाँ, स्पष्टं न श्रूयते। फिर से पूछो बेटा, आवाज। भवान् किं शास्त्रम् अध्ययनं करोति? अहं किं शास्त्रम् अध्ययनं करोमि इति पृच्छति वा? हाँ इति। अस्तु, वस्तुतः संस्कृतस्य एव मम पठने रुचिः वर्तते। सत्यं वदामि यत् अन्यभाषायाः ग्रन्थं यदि हिन्द्याः अपि यदि पठामि चेत् कदाचित् बोरिङ्ग् भवति। पठनकाले यदा अहं छात्रः आसं तदानीं हिन्द्याः उपन्यासान् अहं बहु पठितवान्, परन्तु इदानीं केवलं संस्कृतस्य एव काव्यशास्त्रे मम रुचिः वर्तते। किमपि काव्यम् आगच्छति चेत् झटिः मनः तत्र रोचते। इतोपि एकं संस्मरणं वदामि। कदाचित् रात्रौ निद्रा न आगच्छति, निद्रा गता भवति चेत् केवलम् एकमेव उपायं मां सन्तोषयति, तद् वर्तते संस्कृतश्लोकानां रचना, संस्कृतपद्यानां रचना। तदानीं संस्कृतस्य एव स्मरणं मां तोषयति, अन्यथा बोरिङ्ग् इति कदाचित् जायते यदि तत् न करोमि चेत्। अस्तु, अग्रे कः पृच्छति? सोनल महोदय पृच्छति वा प्रश्नम्? जयतु जिनेन्द्रः, मम नाम सोनल गाला अस्मि। भवत् शिखर महोदय देवालयं गच्छति वा? आम्, अहं प्रतिदिनं देवालयं गच्छामि। पुनः गृहे अपि प्रतिदिनं शास्त्रपठनम् अध्यापनमपि कारयामि। इदानीं शास्त्रस्वाध्यायः अपि चलति इदानीं। पुनः तत्र स्वकीयस्वाध्यायमपि करोमि। कारयामि, करातः। अन्येपि पठन्ति देवालये अथवा समाजे ये जनाः सन्ति तत्र देहली नगरे, ते पठन्ति। इदानीं तु ऑनलाइन चलति, अन्यथा पूर्वकाले तु देवालयं गत्वा एव तत्र पठनं भवति। भवन्तः अपि प्रष्टुं शक्नुवन्ति पुनः। आम्, अहमपि प्रष्टुं शक्नोमि। एवं वा? भवान् मन्थन इत्यस्य परिवारात् एव अनुभूयते किं? देवलालीतः वा भवती? मम परिवारतः अस्ति वा भवती? सोनल महोदय, मम परिवारतः अस्ति वा? न, मम अहं न मन्थन परिवार अस्मि। अहं मैत्र्यम् अस्मि। मम मैत्र्यम् अस्मि। एवं, अस्तु, रुचिका महोदय। जयतु जिनेन्द्र, शिखर महोदय, मम नाम रुचिका जैन अस्ति। अहं बेंगलुरु नगरे निवसामि। भवान् किं शास्त्र अध्ययन गृह मध्ये करोति? किं शास्त्र जैन शास्त्रं भवान् पठति इति?
पुनः एकवारं वन्थन् भवान् वदतु। किं जैनशास्त्रं जैनग्रन्थं भवान् एवं किं जैनग्रन्थम् अहं पठति इति अहं यद् अनुभवामि, किं पठितवान् इति अहं तत् प्रश्नः स्यात् इति। वस्तुतः सामान्यपाठ्यक्रमे अस्माकं यत् चलति स्म तदेव पठितवान्। नूतनं तु केवलम् इदानीम् आचार्य विद्यासागर गुरुवर्याः सन्ति, तेषां याः रचनाः सन्ति संस्कृते अथवा हिन्द्यामपि तान् पाठयामि, पठामि च। इतः पूर्वं सामान्यशास्त्राणि एव भवन्ति, सर्वेपि जानन्तः स्युः। द्रव्यसङ्ग्रहः वर्तते, इष्टोपदेशः इति मम प्रियः ग्रन्थः वर्तते, तत् मया इदानीं पाठितः। पुनः अग्रे अपि पुरुषार्थसिद्धि उपायः इत्यस्य योजना वर्तते, यत् पठिष्यामः। संस्कृते यानि स्तोत्राणि सन्ति, तत्र विशापहारस्तोत्रं वा, भक्तामयस्तोत्रं वा, कल्याणमन्दिरस्तोत्रं वा, अन्यानि अपि स्तोत्राणि सन्ति, तानि अहं पठामि, पाठयामि च। कुञ्जल महोदय पृच्छति भवती? कुञ्जल महोदय भवती प्रश्नं पृच्छति वा? काचित् मञ्जु हस्तं उत्थापितवती। मंजू महोदय, अच्छा वीडियो ऑफ है आपका, एक बार वीडियो ऑन कर लीजिए। कुछ भी देखो, आप लोग जो बातें आप लोग रूम में पहले किया करते थे वही बातें सारी करनी है। ऐसा कुछ नहीं है कि शास्त्र विषय में ही बातें करनी है, कुछ करनी है। सामान्य किम खादति किम पचति, सामान्य सभी बातें कर सकते हो। तो ऐसा नहीं है किसी प्रकार की वो संकोच को प्राप्त मत होइए आप लोग। सत्यम्। अस्तु, रौनक महोदयः। जयतु जिनेन्द्रः, मम नाम रौनकः अस्ति। अहं मुम्बैनगरे निवसामि। देहलीनगरे बहु मेघाः वर्षन्ति वा? आम्, वस्तुतः मासद्वयात् अहं देहल्यां नास्मि। इदानीं राजस्थानप्रदेशे स्वकीय गृहनगरे अस्मि, अतः तत्रत्यां वार्तां न जानामि। पुनः अत्र यत्र अहम् अस्मि तत्र वृष्टिः प्रायः समीचीना भवति इति वक्तुं शक्नोमि। अस्तु अस्तु, तो मैं अभी रूम्स ओपन कर रहा हूँ। तरी आपके स्क्रीन के ऊपर ऑप्शन आएगा जॉइन रूम करके। तरी तत्र एकस्मिन् कक्षे नयन महोदयः भविष्यति, एकस्मिन् शिखर महोदयः। तो वहां पर जो भी है, मैं नहीं भी रहूंगा तो आप लोग बिन संकोच के बातें करिए। यदि एते न वदन्ति तर्हि भवन्तः एव प्रश्नं कुर्वन्तु। शनैः परिचयेन वदन्ति, यतोहि यदा न सन्ति नूतनाः केचन आगच्छन्ति तर्हि लज्जां अनुभवन्ति छात्राः। आम्, अस्तु, नास्ति चिन्ता, अहं वदिष्यामि। जॉइन कर्तव्यं मया? हाँ, जॉइन कर्तव्यम्। तत्र भवान् गतवान् वा? गन्तुमिच्छति वा? माम् इच्छामि। एव अभवत्, मूर्ता न। प्रतीकवर्यः, भवान् कुत्र निवसति? अहं भिण्डनगरे मध्ये हौसिंग कॉलोनी निवसामि। भिण्डनगरे निवसति। तदपि भिण्डनगरं मध्यप्रदेशे अस्ति। आम्। अस्तु, अन्तिम एकनिमेषम् अत्र तिष्ठतु। मध्यप्रदेशीय अस्ति एव वा? अस्तु, पृच्छन्तु। भवन्तः पृच्छन्तु अथवा दिनचर्यादिकम् एतेषां सर्वेषां कृते यत् प्रतिदिनम् एवमेव
होरात्मकं कालं संस्कृतभाषणाय अवश्यमेव समयं ददातु यावत् संस्कृतं सम्यक् रूपेण न आगच्छति। अवश्यं पठन्तु। अनन्तरं शास्त्राध्ययनं कर्तुं संस्कृतभाषायाः एव अध्ययनं कुर्वन्तु। तदानीं मूलज्ञानस्य यत् आनन्दम् आगमिष्यति तस्य का वा चर्चा। इदानीं बहवः विद्वांसः अपि मां पृच्छन्ति, यदा कदाचित् संस्कृतशब्देषु तेषाम् अर्थः न भवति, न ज्ञायते, तदानीं दूरवाणी आगच्छति अथवा वाट्सएप आगच्छति, एतस्य पद्यस्य कः अर्थः अथवा अस्य शब्दस्य कः अर्थः। तर्हि गौरवम् अनुभवामि यत् महान्तः विद्वांसो अपि मां पृच्छन्ति। अहं तु किमपि नास्मि, परन्तु तेषां मनसि का स्थितिः यत् एषः संस्कृतं सम्यक् जानाति, एतस्मात् कारणात् ते मां पृच्छन्ति। अतः भवन्तोपि तथैव कुर्वन्तु। संस्कृतस्य अध्ययनं कृत्वा शास्त्रस्य मूलं जानातु, पुनः स्वकीयं कल्याणम् अवश्यं कुर्वन्तु। एवम् अस्तु, अंतिमं प्रश्नं प्रष्टुम् इच्छति? अंतिम प्रश्न कोई पूछना चाहता है? अस्तु तर्हि भवान् किं श्लोक स्मरामि रात्रिकाले? किं श्लोकं? न अहं स्मरणं न करोमि, रचनां करोमि। नूतनां कामपि रचनां किमपि निमित्तं स्वीकृत्य श्लोकं निर्मामि, रचयामि। तत् पूर्णम् अथवा स्मरणस्य विषये अहं स्तोत्रपाठम् आरभे। तदानीं किमपि भक्तामयस्तोत्रं तस्य व्याकरणात्मकं चिन्तनं कर्तुम् आरम्भं करोमि। पुनः एकवारं मम इदानीं किं जातं, यदि अहम् एकवारं भक्तामयस्तोत्रस्य मनसि पाठम् आरभे, तर्हि चिन्तनम् अन्यत्र गच्छतु, अहं कार्यम् अन्यत्र कुर्यामि, मनसि तत् चलति एव। पुनः आगच्छति यत् अहं 14 श्लोके आगतवान्, इदानीं 26 क्रमाङ्के श्लोके अहम् आगतवान्। तत् श्लोक पाठः यदि एकवारम् आरभ्यते चेत् अन्तपर्यन्तम् अवश्यं भवति, स्वयमेव भवति इति कदाचित् चमत्कारः अथवा काचित् वैज्ञानिकी अस्माकं मानसिकी प्रक्रिया स्यात्, तत् चलति एव, मनसि चलति। एकवारं यदि आरभे चेत् स्वयमेव तत् चिन्तनं चलति, पुनः अन्यत् कार्यमपि साकं चलतु वा न चलतु। एवम् अस्तु, आगच्छन्तु मूले कक्षे। आगताः वा? इतोपि अवशिष्टाः? अस्तु, छात्रद्वयम् अवशिष्टमस्ति, त्रयं भवतु। तर्हि अधुना समयः विलम्बितः भवति, अतः अधिकं न वदामि। तथापि भवन्तः सर्वे अपि अत्र 10 दिवसेषु यत्किमपि अध्ययनं कृतवन्तः, यत्किमपि सर्वे अपि पठन्ति, परन्तु यावत् पर्यन्तम् अभ्यासः न भवति तावत् पर्यन्तं तस्य लाभः अपि अभ्यासेनैव सिद्ध्यन्ति कार्याणि न मनोरथैः। तर्हि यावत् पर्यन्तं, यतोहि एवम् अस्ति कि प्रतिदिनं समयः न मिलति, कदाचित् रुचिः न भवति, कदाचित् मनः न भवति, परन्तु प्रतिदिनं 10 निमेष मतलब 10 मिनिट, 10 निमेष यावदपि वार्तां करोतु अथवा वाक्यानि लिखन्तु। 10 मिनट में 4-4 शब्द के लगभग 50 वाक्य तो आराम से कोई भी लिख सकता है आप में से। तो यदि इतना भी आप प्रतिदिन करते रहोगे तो मुझे लगता है कि आगे लेवल 2 चालू होने के पहले तक जो आज तक गलतियां हो रही थी वो नहीं होंगी। वैसे प्रायः प्रतिदिनं यदा एवमेव भवति, प्रतिदिन कक्षानन्तरम् एवमेव छात्राः परस्परं वार्तां कुर्वन्ति। प्रतिदिन जो आज तक गलतियां नहीं हो रही थी वो सारी गलतियां आज हुई है। अब अहम न जानामि कस्मात् किं कारणमस्ति, कदाचित् भीतिः भवति, कदाचित् मनसि चिन्ता अस्ति कि क्या पूछूं, यतोहि
माता माता होती है तो मातुलः किं करोति, भ्रातृजाया किं करोति, अनुजः किं करोति, तत्सर्वमेव आगच्छति। तर्हि परन्तु अन्यः कश्चित् विद्वान् अस्ति तर्हि तेन साकं किं वार्तां नाम कां वार्तां तत् भवति, तत्र परीक्षणकाले एव वस्तुतः एतादृशयः त्रुटयः भवन्ति। एतेषु अनेकैः तत्र वार्तालापः अपि सज्जितः, नाम यथा डायलॉग राइटिंग इति बहु सुन्दरतया लिखितं। तर्हि केचन जनाः अत्र सन्ति बहु सुन्दररूपेण कुर्वन्ति। तर्हि अंतिमं परीक्षा के रूप में आप लोगों के लिए इतना है, आपको 6 ऐसे डायलॉग लिखने हैं जिसमें 2 लोग या 3 लोग बातें कर रहे हैं। तत्र न्यूनाति न्यूनम तत्र 20 वाक्यानि भवेयुः, 20 वाक्य कम से कम होने चाहिए एक डायलॉग में। ऐसे 6 डायलॉग अलग अलग तैयार करके रखने हैं और उनमें से किसी भी एक डायलॉग पे आपको वीडियो बनानी है और उस वीडियो पे आपको बातें करनी है। ठीक है, जैसे नमो नमः, भवान कथम अस्ति, अहम, जैसे आप लोगों ने परिचय की वीडियो बनाई थी तो वैसे ही वीडियो आपको इसके ऊपर भी बनानी है। और 1 सितंबर से 5 सितंबर के लिए वो एक लिंक ओपन होगी, उस लिंक में आपको अपना पूरा ये काम जितना भी असाइनमेंट है ये अपलोड करना है और इसके अनुसार से ही आपकी सारी मार्किंग की जाएगी। तो परीक्षा इससे भिन्न कुछ भी नहीं है, सब करेक्शन कर करके सम्यक प्रकार से सब प्रकार के वाक्यों की रचना करनी है, 6 अलग अलग डायलॉग लिखने हैं। और जो परिचय की वीडियो थी एक वो, एक अभी एक वीडियो बनेगी वो, और 6 डायलॉग ये आपको सबमिट करने हैं। तो अंतिम सीमा है 5 सितंबर, उसके पहले पहले आपको सभी चीजें अपलोड कर देनी है। अधुना आदरणीयाः शिखरचंद्रवर्याः, मैंने कल रात को नाम अचानक ही फोन किया कि बिल्कुल ध्यान भी नहीं रहा था, तथापि आदरणीयाः अचिरम एव उक्तवन्तः कि अहम आगच्छामि, चिंता नास्ति। अतः तेषां कृते बहुशः धन्यवादाः। तथा च नयन महोदयः अपि यदा कदापि अहम आदेशम् एव ददामि तथापि सः अचिरम एव नाम निशंक रूपेण सदैव मम साहाय्यं करोति, मम सहपाठी रूपेण अपि वर्तते। क्योंकि स्मारक में बहुत ज्यादा मतलब ऐसे बहुत ज्यादा शास्त्री नहीं है जो सभी लोग संस्कृत में बात करते हैं। अतः जब भी मुझे संस्कृत में कुछ भी बातें करने का मन हो और कुछ शास्त्रीय विषय नहीं भी हो तो मैं नयन को फोन लगा देता हूँ, कुछ तो संस्कृत में बातें होंगी, कुछ तो होगा। अतः भवन्तः अपि एवमेव अपने अपने दोस्त या घर में आप लोगों ने सिखाया है। अत्र अहम शिखर महोदयं वक्तुम् इच्छामि। अत्र केचन जनाः स्वकीय मातामहीं पितामहीं अथवा नाम श्वशुरीं संस्कृतं पाठितवन्तः, परिचय आदिकं। यथा रौनक महोदयः अस्ति, अभिषेक महोदयः अस्ति, एते स्वकीयं मातरमपि संस्कृतं पाठितवन्तः। सोनल महोदया अस्ति, सा अपि स्वकीयां श्वशुरीं खलु तत्र संस्कृतं पाठितवती। तर्हि अनेके जनाः सन्ति, अन्येपि सन्ति, केचन बालकान् पाठितवन्तः। तर्हि सर्वेषामपि अहम् इतः स्वागतं करोमि। 10 दिन आपने बहुत कुछ सीखा, आप सीखते रहिए। और दोनों ही अतिथियों का आप दोनों ही आए तो अनेक अनेक साधुवाद और धन्यवाद पुनः पुनः मैं ज्ञापित करता हूँ। अंतिम मंगलम इतः उच्चारयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांतिः शांतिः शांतिः। जयतु भारतम्, जयतु संस्कृतम्, जयतु भारतम्, जयतु जिनेन्द्रः, जयतु भारतम्, जयतु जिनेन्द्रः। थैंक यू धन्यवाद। धन्यवाद सर्वेषां धन्यवादाः। माम् आहूतवन्तः इति निमित्तमपि अहं धन्यवादान् ज्ञापयामि। चलो सर्वेभ्यो नमो नमः। चलिए, येषां जिनका कल से 10 लक्षण पर्व है और अथवा जिनका आज पर्युषण पर्व समाप्त हो रहा है, सभी के लिए शुभकामना। उत्तम क्षमा च, उत्तम क्षमा, पक्षतोऽपि उत्तम क्षमा। उत्तम क्षमा।